धनी में गेलो रामचंदु भावये कुदासु। धनी में गेलो रामचंदु भावये कुदासु। भजतल्यांक राखचो रामु में गेलो हो विश्वासु। भजतल्यांक राखचो रामु में गेलो हो विश्वासु। धनी में गेलो रामचंद्र भावये कुदासु। हृदय मंदिरांतु श्रीरामु करता वासु। हृदय मंदिरांतु श्रीरामु करता वासु। नाशु पावनु वत्ता तेन्ना मनाचो तोलासु। नाशु पावनु वत्ता तेन्ना मनाचो तोलासु। धनी में गेलो रामचंद्र भावये कुदासु। शरणु जावनु करता कोण की रामालो उडकासु। शरणु जावनु करता कोण की रामालो उडकासु। धावनु पावनु रामचंद्र दिता तो आश्वासु। धावनु पावनु रामचंद्र दिता तो आश्वासु। धनी में गेलो रामचंद्र भावये कुदासु। धनी में गेलो रामचंद्र भावये कुदासु। भजतल्यांक राखचो रामु में गेलो हो विश्वासु। ಕಮಲನಾಭನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ, ನಮ್ಮ ಕಮಲನಾಭನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ಹರೇ ರಾಮ ಹರೇ ರಾಮ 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 ಹರೇ ಹರೇ, ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಗೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ, ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ಹರಿನಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಗೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ, ಗೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ, ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ಹರಿನಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಲಜ್ಜೆ ಬಿಟ್ಟು ಕುಣೀರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ, ಲಜ್ಜೆ ಬಿಟ್ಟು ಕುಣೀರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಪುರಂದರ ವಿಠಲನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ, ನಮ್ಮ ಪುರಂದರ ವಿಠಲನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು, ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಹರೇ ರಾಮ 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 ಹರೇ ಹರೇ, ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. हरे राम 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 हरे राम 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 हरे राम हरे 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 कृष्णा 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 हरे हरे राम राम हरे हरे कृष्ण कृष्ण हरे हरे। कमले कमलाले कमले कमलाले कमले कमलाले कमले कमलाले कमले। प्रभु आने मंदिर आने प्रभु आने मंदिर। श्री रामाचा गजर होऊनी गजर होऊनी पावन त्रिभुवन झुकते चरणी। भक्त रंगले गुणी गायनी भक्त रंगले गुणी गायनी भक्ती युगाची ललकारी गा ललकारी प्रभु आले मंदिरी आले प्रभु आले मंदिरी। विजय पताका श्री रामाची विजय पताका श्री रामाची श्री रामाची विजय पताका श्री रामाची झणकते अंबरी प्रभु आले मंदिरी आले प्रभु आले मंदिरी आले प्रभु आले मंदिरी। ಹಗಲು ಇರುಳು ಹರಿಪದ ಯೋಗ ತೋರಿಸೆ ಹಗಲು ಇರುಳು ಹಗಲು ಇರುಳು ಹಗಲು ಇರುಳು ಹರಿಪದ ಯುಗ ತೋರಿಸೆ. त्रेताकल्पे वैवस्वतमनन्तरे अष्टाविंशतिमे युगचतुष्के अत्र कलियुगे प्रथमचरणे बौद्धावतारे वर्तमाने क्रोधिनाम संवत्सरे दक्षिणायणे ग्रीष्मतो आषाढमासे कृष्णपक्षे अद्य सप्तम्यां तिथौ अद्य स्थिरवासरयुक्तायां विष्णुनक्षत्रे विष्णुयोगे विष्णुकरणे एवं गुणविशेषणविशिष्टायां शुभपुण्यतिथौ श्रीमन्मध्वाचार्याणां रत्कमलमध्ये निवासी अनन्तकल्याण गुणपरिपूर्ण क्षीराब्धिजायि श्रीमद्वल्लभ श्री विष्णुप्रेरणया श्री विष्णुप्रीत्यार्थं गुरुवन्तर्गत श्री चातुर्मास्य व्रत प्रारंभंगात्वेन भारतीरमण मुख्य प्राणंतस्थित श्री वेद भारतीरमण मुख्य प्राण सीतापति रामचंद्र वीर विठ्ठलात्मक श्री वेदव्यास मूर्ति प्रीत्यर्थम तंत्रसारोक्त विधिना यथा संभवम यथा मिलितोपचारैः श्री वेदव्यास पूजां करिष्ये। तदं कलश पूजादिकं कर्म करिष्ये। कलशद्वयमुखे षट्कोणपद्ममिलिख्य तत्र बुधवर्णन्त्रयामि लक्ष्मीनारायणं ध्यात्वा गन्धोदक तुलसी पुष्पाणि क्षिप्त्वा हस्तेन सर्वकलशान् पृष्ट्वा मन्त्रान् जपेत। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाजिताः मूले ततो ब्रह्मा मध्ये मातृगणात्मदाः कुक्षौ तु सागराः सर्वे कुक्षौ सप्तद्वीपाः ऋग्वेदो तैजुर्वेद सामवेदो एतर्वणः अङ्गैश्चिता सर्वे कलशाम्बुसमाजिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरिता आयान्तु देवपूजातं धृतक्षयकारकाः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु। गंगा गोदावरी कृष्णा प्रयागा द्वारका सह आवाय पंचगंगा सर्वपापराशुभाः। इमं मे गंगे सिंधु मेधोर्नद्यो जदि गंगावाहनि विनियोगः। ॐ इमं मे गंगे यमुने सरस्वती शुतुद्रे सोमसजता परुष्ण्या अस्यज्ञाम रुद्रदेवितस्तयार्जीकीये शृणुया शुचोमाया सीतासि ते सरिते यत्र संगते तत्राप्लता स्वदिवमुत्पतन्ति एवै तन्वां विसृजन्ति धीरास्ते जनासु अमृतत्वं भजन्ते। उम्या प्रवतो निवत उद्वत उदन्वतीरनुदकाश्चयाः तास्मभ्यं पयसा पिन्वमाना शिवा देवीरशत पापोन्दु सर्वा नद्यो अश्विमिला भवन्तो। कलशद्वयमुखे निर्विशिगणातं तार्क्ष्यमुद्रा अमृतिकरणातं धेनुमुद्रा पवित्रीकरणातं शङ्खमुद्रा दिग्वन्दनातं गदामुद्रा संरक्षणातं चक्रमुद्रा पञ्चमुद्रा प्रदर्श्य प्रथमकुम्भे मुखे श्रीनारायणाय नमः पूर्वाचतुर्दिशो वासुदेवाय नमः संकृष्णाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः द्वितीये पूर्वाचतुर्दिशो ओम अनिरुद्धाय नमः प्रद्युम्नाय नमः संकृष्णाय नमः वासुदेवाय नमः मुखे श्रीनारायणाय नमः। पीठपूजां करिष्ये। मूलपीठमध्ये मूलमन्त्रेण ओम ओं नमो नारायणाय ओम पं परदेवताय नमः देवसव्ये गुरुभ्यो नमः दक्षिणें सं सर्वदेवताभ्यो नमः सुसव्ये समग्रुभ्यो नमः आग्नेयादिकोणेषु पादादो भागे ओं गं गरुडाय नमः दुर्गाय नमः ओं सं सरस्वत्यै नमः पादोर्धो भागे तेषु विवेकोणेषु धर्माधिपते ओं यं यमाय नमः ज्ञानाधिपते वां वायवे नमः वैराग्याधिपते शिवाय नमः ऐश्वर्याधिपते इन्द्राय नमः पुरादिषु फलकेषु अधर्माधिपते ओं निरतये नमः अज्ञानाधिपते ओं दुर्गाय नमः वैराग्याय काम कामाय नमः ऐश्वर्याय रुद्राय नमः पीठात्मनें परमपुरुषाय नमः तदुपराधारूपिणीं शं शक्ते नमः तदुपरे ओं वायुकूर्माय नमः तदुपरे ओं अनन्ताय नमः तदुपरे ओं परं पृथिव्यै नमः तन्मध्ये ओं क्षीं क्षीरसागराय नमः तन्मध्ये ओं श्वें श्वेतद्वीपाय नमः तन्मध्ये दिव्यरत्न महात्मण्टपाय नमः तन्मध्ये ओं पं पद्माय नमः तन्मध्ये षट्कोणपद्मं तन्मध्ये सूर्यमण्डले ओं नाम नारायणाय नमः तदुपरे सोममण्डले ओं विष्णवे नमः तदुपरे हुताशमण्डले ओं नाम नारसिंहाय नमः देवसवे सत्त्वाभिमानिने ओं श्रीं श्रियै नमः दक्षिणे रं रजोभिमानिने ओं भूं भूम्यै नमः पृष्ठे दन्तमोभिमानिने ओं दुं दुर्गाय नमः पुराय सोपाने जो ओं आत्मने नमः मन्त्रात्मने नमः पं परमात्मने नमः ओं ज्ञां ज्ञानात्मने नमः पद्मस्य पुरादर्शजलु तन्मध्ये च ओं इं विमलायै नमः ओं मुत्कर ಶ್ರೀರಂಗ ವಿಠಲ ಶ್ರೀರಾಮ ನಿನ್ನ ಪಾದವನ್ನು ಶ್ರೀರಾಮ ನಿನ್ನ ಪಾದವನ್ನು ಮೋಹನ ಗುಣಧಾಮ ನಿನ್ನ ಮೋಹದ ಪಾದ ಮೋಹನ ಗುಣಧಾಮ ನಿನ್ನ ಮೋಹದ ಪಾದ ಶ್ರೀರಾಮ ನಿನ್ನ ಪಾದ. मम कं कल्किने नमः शिं शिवशुमाराय नमः। आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुतो भव सन्मुखो भव अवकण्ठितो भव पूजाङ्ग्राणवरदो भव प्रसीद प्रसीद। द्वितीये शिंशुमारादि शतकलभिस्सागच्छ भगवन्तं श्रीमन्नारायणम् आवाहयामि। ॐ सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात् स भूमिं विश्वतो व्रत्वात्यतिष्ठन्याङ्गुलम्। ॐ ॐ नमो नारायणाय ॐ ॐ शिं शिंशुमाराय नमः। ॐ कं कल्किने नमः। ॐ बुं बुद्धाय नमः। ॐ तं दत्तात्रेयाय नमः। ॐ कं कृष्णाय नमः। ॐ एं वेदव्यासाय नमः। ॐ रां राघवाय नमः। ॐ हां भार्गवाय नमः। ॐ मां आमनाय नमः। ॐ नरसिंहाय नमः। ॐ वराहाय नमः। ॐ कुं कूर्माय नमः। ॐ मत्स्याय नमः। ॐ तन्तुर्याय नमः। ॐ प्रां प्राज्ञाय नमः। ॐ दैं तेजसाय नमः। ॐ विश्वाय नमः। ॐ अनिरुद्धाय नमः। ॐ प्रं प्रद्युम्नाय नमः। ॐ सं सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ ज्ञां ज्ञानात्मने नमः। ॐ पं परमात्मने नमः। ॐ आं आत्मने नमः। ॐ कं कृष्णाय नमः। ॐ हरये नमः। ॐ उपेन्द्राय नमः। ॐ जं जनार्दनाय नमः। ॐ अच्युताय नमः। ॐ नानशिवाय नमः। ॐ दोक्षजाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनिरुद्धाय नमः। ॐ मम वासुदेवाय नमः। ॐ सं सङ्कर्षणाय नमः। ॐ दां दामोदराय नमः। ॐ पं पद्मनाभाय नमः। ॐ ऋषिकेशाय नमः। ॐ श्रीं श्रीधराय नमः। ॐ मां वामनाय नमः। ॐ त्रीं त्रिविक्रमाय नमः। ॐ मम मधुसूदनाय नमः। ॐ विष्णवे नमः। ॐ गों गोविन्दाय नमः। ॐ मां माधवाय नमः। ॐ नां नारायणाय नमः। ॐ शं नृसिंहाय नमः। ॐ लं लाळुकाय नमः। ॐ हंसाय नमः। ॐ संसारात्मने नमः। ॐ शं षड्गुणाय नमः। ॐ शं शान्ततमिले नमः। ॐ वराय नमः। नीपते नमः। ॐ भं भगाय नमः। ॐ बं बलिने नमः। ॐ फं फलिने नमः। ॐ पं पराय नमः। ॐ नं नम्याय नमः। ॐ दं धन्विने नमः। ॐ दं दण्डिने नमः। ॐ तं तपाय नमः। ॐ तं ताराय नमः। ॐ नन्नात्मने नमः। ॐ ढं धरिणे नमः। ॐ ढं डरकाय नमः। ॐ ढं ठलकाय नमः। ॐ ढं टङ्किने नमः। ॐ ययमाय नमः। ॐ झं झाटितारे नमः। ॐ छं छन्दोगम्याय नमः। चं चार्मङ्गाय नमः। गं घसाराय नमः। गं घर्माय नमः। गरुडासनाय नमः। खं कपतये नमः। गं कपिलाय नमः। महार्धगर्भाय नमः। अन्ताय नमः। औरसाय नमः। मोजोभ्रते नमः। ॐ ऐं मैराय नमः। मेकात्मने नमः। ॐ नुं नृषाय नमः। नुं मृगाय नमः। ऋतुम्बराय नमः। मुमूर्जाय नमः। मुग्राय नमः। मीशाय नमः। मीन्द्राय नमः। आं आनन्दाय नमः। अं अजाय नमः। आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव सन्मुखो भव कुण्ठितो भव पूजाङ्ग्राणवरदो भव प्रसीद प्रसीद। ॐ पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उताम्रतत्त्वस्येशानो धन्येनातिरोहति। आसनं समर्पयामि सान्निध्यात् न्यासांश करिष्ये। ॐ ॐ नमो नारायणाय। ॐ ॐ नमो नारायणाय। ॐ ॐ नमो नारायणाय। ॐ मैतिमन्त्रेण प्राणायामः। वासुदेवादिका शुक्ररक्तपीताशरोज्ज्वलाः चक्रशृङ्गदाब्जेत प्रथमो मुसलीहली शशङ्कचक्रस्त्वपरस्तृतीयः शार्ङ्गबाणमान् शशङ्कचक्रस्तुर्यस्त्वचक्रशङ्कादिचर्मवान्। ॐ भू अग्न्यात्मने अनिरुद्धाय हृदयाय नमः। ॐ भुवः वायुवात्मने प्रद्युम्नाय शिरसे स्वाहा। ॐ स्वाहा सूर्यात्मने सङ्कर्षणाय शिखायुड। ॐ भूर्भुवः स्वाहा प्रजापत्यात्मने श्रीवासुदेवाय कवचाय ॐ। ॐ सत्यात्मने नारायणाय अस्त्राय फट। एतेषां मातृका मन्त्राणाम् अन्तर्यामि ऋषिः देवी गायत्री मुखे अजादुपि लक्ष्मीनारायण देवता हृदये मातृकान्यासे विनियोगः। उद्यद्भासुमाभासुदानन्देकदेवान् चक्रशङ्करा पद्मधरोध्येयोमीश्वरः स्वमूर्तिगणमध्यगः ब्रह्मवायुशिवाहीश विपैशक्रादिकैरपि सेव्यमानोदिकं भक्त्या नित्यनिशेषशक्तिमां तादृरूपाजपञ्चाशत् ज्ञानमुद्रा भयोद्यताः टङ्कीदण्डीज तन्वी च तत्तद्युक्ता सुवामतः ध्यायेन्द्रसिंहमृतरवित्नेत्रं जानुप्रसक्तकरयुग्ममतापराभ्यां चक्रं धरं च ददतं प्रेया समेतं जिग्मांशुकोटिदिगतेज समग्रशक्तिम् अजादिरूपी लक्ष्मीनारायण प्रेण्या यदादिरूपी लक्ष्मीनारायण प्रीत्यर्थं मातृका न्यासं करिष्ये। ॐ मम जाय नमः शिरसि। ॐ मां आनन्दाय नमः सर्वस्मिन् मुखे। ॐ इन्द्राय नमः दक्षिणनेत्रे। ॐ ईशाय नमः वामनेत्रे। ॐ मुग्राय नमः दक्षिणकर्णे। ॐ मूर्जाय नमः वामकर्णे। ॐ मृतुम्बराय नमः दक्षिणासापुटे वामनासापुटे। ॐ नृषाय नमः दक्षिणकपोले। ॐ नृजये नमः वामकपोले। ॐ मेकात्मने नमः ऊर्ध्वोष्ठे। ॐ मैराय नमः दरोष्ठे। ॐ मोजोभ्रते नमः ऊर्ध्वदन्तपङ्क्तौ। ॐ औरसाय नमः दन्तपङ्क्तौ। ॐ मन्ताय नमः मूर्ध्नि। ॐ महार्धकर्माय नमः वाचि दक्षिणबाहु सन्धिशक्ते अग्रे च। ॐ कं कपिलाय नमः। ॐ कं खपते नमः। ॐ मृडासनाय नमः। ॐ धर्माय नमः। ॐ साराय नमः। ततो वामबाहु सन्धि चतुर्थ अग्रे च। ॐ चञ्चार्मङ्गाय नमः। चं चन्दोगम्याय नमः। जं जनार्दनाय नमः। जं झाडिताय नमः। यमाय नमः। ततो दक्षिणपादसन्धिष्वग्रे च। ॐ टङ्टङ्गिने नमः। टं ठलकाय नमः। टं डरकाय नमः। टं धरिणे नमः। टं नात्मने नमः। वामपादसन्धिष्वग्रे च। ॐ तं ताराय नमः। तं तपाय नमः। तं दण्डिने नमः। तं धन्विने नमः। ॐ नं नम्याय नमः। ॐ पं पराय नमः दक्षिणकुक्षो। ॐ पं बलिने नमः वामकुक्षो। ॐ पं बलिने नमः पृष्ठे। ॐ पं भगाय नमः गुह्ये। ॐ मनवे नमः तुन्द्ये। ॐ विद्याय नमः हृदि। ॐ रं रामाय नमः त्वचि। ॐ लं लक्ष्मीपते नमः चर्मणि। ॐ वराय नमः मांसे। ॐ शं शान्तसविदे नमः रुधिरे। ॐ शं षड्गुणाय नमः मेधसि। ॐ संसारात्मने नमः मज्जाय नमः हंसाय नमः अस्थिसन्धिशो। ॐ लं लाळुकाय नमः प्राणे। ॐ क्षं नृसिंहाय नमः जीवे मातृका नासीन श्री वेदव्यासमूर्ति प्रियताम्। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ इति मन्त्रेण प्राणायामः। ॐ भू अग्न्यात्मने अनिर्धारयाय नमः। भुव वायुत्मने प्रद्युम्नाय श्रुते स्वाहा। ॐ स्वाहा सूर्यात्मने शङ्करणाय शिखायुट। ॐ भूर्भुवः प्रजापत्यात्मने। ॐ सत्यात्मने नारायणाय अस्त्राय फट। एतेषां तत्त्वमन्त्राणाम् अन्तर्यामि श्री श्री देवी गायत्री मुखे शक्त्यादितत्त्वरूपी श्री नारायण देवता हृदये नोपवर्णानि द्विभुजान्यपि शेषता कृताञ्जलि पुटानेव प्रधानं तमरे प्रदे तत्त्वान्तर्यामि श्री लक्ष्मीनारायण प्रेरणया श्री लक्ष्मीनारायण प्रीतिं तत्त्वन्यासं करिष्ये। शक्त्यात्मे लक्ष्मीनारायणाभ्यां नमः। ॐ प्राय प्रतिष्ठात्मे लक्ष्मीनारायणाभ्यां नमः। ॐ प्राय संविदात्मे लक्ष्मीनारायणाभ्यां नमः। ॐ प्राय स्फूर्त्यात्मे लक्ष्मीनारायणाभ्यां नमः। ॐ प्राय। ओम मत्स्याय नमः ओम कूर्माय नमः ओम वराहाय नमः ओम नरसिंहाय नमः ओम वामनाय नमः ओम भार्गवाय नमः ओम राघवाय नमः ओम कृष्णाय नमः ओम बुद्धाय नमः ओम कल्किने नमः अनंताय नमः विश्वरूपाय नमः पंचमावरणं समर्पयामि। ओम अनंताय नमः ब्रह्मणे नमः ओम वायुवे नमः ईशानाय नमः अग्निकोणिजो नमः वारुणे नमः ओम गायत्रे नमः भारते नमः किं गिरिजाय नमः देवस्य देव ओम गरुडाय नमः तत्त्वापाते ओम सप्तपर्णे नमः चक्रावरण पूजां समर्पयामि। ओम अग्नाय नमः ओम अग्नये नमः ओम यम यमाय नमः निरतये नमः ओम वरुणाय नमः ओम वायुवे नमः ओम सोमाय नमः ईशानाय नमः अनंताय नमः ब्रह्मणे नमः समावरण पूजां समर्पयामि। ओम यत् पुरुषं वेदधुकतिधाव्य कल्पयन् मुखं किमस्य को बाहु काउ रूपादाउ चेते ओम नमो नारायणाय धूपं समर्पयामि। ओम ब्राह्मणोऽस्य मुखमादे राजन्यकृतः सूतदशैद्वैष पद्भ्यां शूद्रो अजायत। ओम नमो नारायणाय ओम दीपं समर्पयामि। ओम चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रचाग्निश्च प्राणवायुरजायत। ओम नमो नारायणाय ओम नैवेद्यं समर्पयामि। ओम नाभ्यासिदन्तरिक्षं श्रीकृष्णोदौतमावर्तदा पद्भ्यां भूमिदिशस्तोत्रा तथा लोकान् अकल्पयन्। ओम नमो नारायणाय ओम ताम्बूलं समर्पयामि। ओम सप्तास्यासनपरिधेयस्तसमेदाक्तदा ओम नमो नारायणाय ओम नीराजनं समर्पयामि। यज्ञमाजन्त देवाः धर्माणि कृतमान्यासन्न तेहनाकं महिमानसतिं यत्र पुरे साध्यासन्ति देवाः। ओम नमो नारायणाय मन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे। नमोऽस्तु नन्दाय सहस्रमूर्ते सहस्रपादाक्षिजरोर्भावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारणे नमः। प्रदक्षिण नमस्कारां समर्पयामि। कलशकीर्तिमायुषं प्रज्ञामेधां जयम्बलं योगितां पापानि च पुण्यवृद्धिं च साधयेत्। सर्वक्षेत्रमयो यत्ना सर्वतीर्थमयो यतः अतो हरिप्रियं पूर्णकुम्भमोदे समर्पयामि। कलशं पूलं जपेत् द्वादश संख्यया। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयेत्। अनेन कलश पूजाराधनेन भगवान् श्री भारतीरमण मुख्य प्राणान्त श्री वेदव्यासमूर्ति प्रियतां प्रीतो भवतु। तत्तत्रे कृष्णार्पणमस्तु। ओम नारायणाय विद्महे पावमानाय धीमहि तन्नो शङ्करः प्रचोदयात्। ओम पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्करः प्रचोदयात्। ओम पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्करः प्रचोदयात्। शङ्ख पद्म गरुड सुरभिमुद्रा प्रदर्श्य मूलेन अष्टवारम् अभिमन्त्र्य ओम नमो नारायणाय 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 ओम शङ्करदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहनं समर्पयामि आसनं समर्पयामि पाद्यं समर्पयामि आचमनं समर्पयामि पुस्तकं समर्पयामि पुनराचमनं समर्पयामि इत्यष्टोपचारात् तुलसीदं समर्पय। ततोऽन्यकलशेषु तुलसी पुष्पं निधाय तेनोदकेनोद्धरण्या पञ्चोदयेत्। अर्घ्यं वायुपदे प्रोक्तं नैऋत्यां पाद्यमेव च ईशेत्वाचमनीयं च स्नानेन चानेकोणके मध्ये द्वे सर्वपात्राणां सिद्धतोयेन पूरयेत्। एकं स्यान्मधुपर्केन यत् पुनराचमनाय च इति एतास्थानं निधाय। अर्घ्ये नमः आद्ये सरस्वत्यै नमः आचमने रत्यै नमः मधुपर्के पितामहाय नमः पुनराचमनीये शान्त्यै नमः स्नानपात्रे वरुणाय नमः इति सम्पूज्य अर्घ्ये पाद्ये काञ्चनमुद्रा आचमने गोकर्णमुद्रा मधुपर्के सुकरीमुद्रा पुनराचमनीये औषधमुद्रा स्नानपात्रे शङ्खमुद्रा इति षण्मुद्राः प्रदर्श्य नटवारमभिमन्त्र्य ओम नमो नारायणाय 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 ओम अनेन षट्पात्र पूजाराधनेन प्रियतां तत्सते कृष्णार्पणमस्तु। हीरे ओम गोविन्दाय नमः। दधिने ओम वामनाय नमः वामनम् आवाहयामि। धृते ओम विष्णवे नमः विष्णुम् आवाहयामि। मधुनि मधुसूदनाय नमः मधुसूदनम् आवाहयामि। शर्करायाम् ओम अच्युताय नमः अच्युतम् आवाहयामि। प्रदर्श्य पंचमुद्रा प्रदर्श्य मूले नष्टवारम् अभिमन्त्र्य ओम नमो नारायणाय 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 ओम कृष्णार्पणमस्तु। गन्धोदके श्री वेदव्यासाय नमः इति सम्पूज्य मूलेनाभिमन्त्र्य। देवस्य पीठपूजां करिष्ये। मूलपीठमध्ये मूलमन्त्रेण ओम देवतायै नमः। पादोभागे देशेव कोणेषु धर्माधिपते ओम यमे ज्ञानाधिपते ओम मायवे नमः वैराग्याधिपते शिवाय नमः ऐश्वर्याधिपते नमः पूर्वाधिपते अधर्माधिपते निरते नमः अज्ञानाधिपते दुर्गाय नमः वैराग्याधिपते काम कामाय नमः अनैश्वर्याधिपते रुद्राय नमः पीडातुमते परमपुरुषाय नमः तदुपरि आधारूपिणे शं शक्ते नमः तदुपरि नमः माय पूर्माय नमः तदुपरि अनन्ताय नमः तदुपरि ब्रह्मदेवे नमः तन्मध्ये क्षीरसागराय नमः श्वेतद्वीपाय नमः तन्मध्ये दिव्यरत्न महामण्डपाय नमः तन्मध्ये शकुणपद्मं तन्मध्ये शकुणपद्मं जात्वा तन्मध्ये सूर्यमण्डले ओम नाम नारायणाय नमः तदुपरि सोममण्डले विष्णवे नमः तदुपरि उपाचमण्डले ओम नाम नारसिंहाय नमः श्रीं श्रीं नमः दक्षिणे रमजोऽभिमानिन्ये भूभूमे नमः पृष्ठे तन्तमोऽभिमानिन्ये दुर्गाय नमः आत्मने नमः पं परमात्मने नमः ज्ञानात्मने नमः पुरादर्शनेषु तन्मध्ये च ओम विमलाय नमः उत्कर्षिण्यै नमः ज्ञानाय नमः क्रीं क्रियाय नमः यं योगाय नमः परं प्रव्याय नमः संसत्याय नमः विविशानाय नमः गुरुवाय नमः तदुपयोगपीठ स्वरूपात्मने अनन्ताय नमः विशोरात्मभूताय दिव्यतमयाय च प्रधानपुरुषेशाय महापीठाय ते नमः इति पीठदेवता आवाय आसनादिकं देवेन सदद्यात्। मूलेन प्राणायामः सेव्यमानोदिकं भक्त्या नित्यनिशेषु शक्तिमान् मूर्तयोषाध्येयाचक्रशङ्कराभयैः युक्ता प्रदीपवर्णा च सर्वाभरणभूषिताः विज्ञानरोजे परिपूर्णा। सूर्यात्मशङ्करणाय भूर्भुवस्सुः प्रजापत्यात्म वासुदेवाय कोचायुम ओम सत्यात्म सत्यमात्मने नारायणाय फट। एतेषां मात्रका मन्त्राणाम् अन्तर्यामि श्री देवी गायत्री मुखे अजातुपि लक्ष्मी नारायण देवता हृदये उद्यद्भासु समाभासुदानन्दिक देवान् चक्रशृङ्गदा पद्मधरोध्येयोमीश्वरः लक्ष्मीधराभ्यामातिष्ठ समूतिगणमध्यकः ब्रह्मवायुशिवाय सेव्यमानोदिकं भक्त्या नित्यनिशेषशक्तिमान् मूर्तयोषाभिधेया चक्रशङ्कराभयैः युक्ता प्रदीपवर्णा च सर्वाभरणभूषिताः ज्ञानमुद्रा भयोद्यताः चक्रं धरं च दत्तं प्रिया समेतं दिग्मांशकोटिगते समग्रे शक्तिं अजादुर्पि लक्ष्मीनारायण प्रेण श्री लक्ष्मीनारायण प्रीत्यर्थं मातृकान्यासं करिष्ये। ओम जाय नमः शिरसि ओम आनन्दाय नमः सर्वस्मिन् मुखे ओम इन्द्राय नमः दक्षिणनेत्रे ओम ईशाय नमः वामनेत्रे ओम मुग्राय नमः दक्षिणकर्णे ओम ऊर्जाय नमः वामकर्णे ओम मृतम्राय नमः दक्षिणासापटे ओम मृगाय नमः वामनासापटे ओम लम्लशाय नमः दक्षिणकपे ओम दुन्दजे नमः वामकपले ओम एकात्मने नमः ओम एकामूर्धये ओम ऐराय नमः धरोष्ठे ओम मोजो भते नमः उद्दन्तपङ्क्तो ओम मूर्ताय नमः दुदन्तपङ्क्तो ओम मन्ताय नमः मूर्धे ओम महार्धगर्भाय नमः वाचि ततः दक्षिणबाहु सन्धिचक्रे अग्रे च ओम कङ्कपिलाय नमः ओम कङ्कपते नमः गरुडासाय नमः गङ्गर्माय नमः गङ्गसाराय नमः वामबाहु सन्धिचक्रे अग्रे च चञ्चार्वङ्गाय नमः चञ्चलोमे नमः चञ्जनाथाय नमः चञ्जाटिकाय नमः यज्ञमाय नमः दक्षिणपाद सन्धिचक्रे च टण्टङ्गिने नमः टण्टकाय नमः टण्टकाय नमः टण्टने नमः टण्टनात्मने नमः वामपाद सन्धिचक्रे च ओम तन्ताराय नमः ओम तन्ताराय नमः तन्धनिने नमः तन्धन्विने नमः नम्नम्याय नमः ओम पराय नमः दक्षिणकोक्षो ओम पम्पलिने नमः वामकोक्षो ओम पम्पलिने नमः पृष्ठे ओम बम्बगाय नमः गुह्ये ओम मनवे नमः तुन्दे ओम यज्ञाय नमः हृदये ओम रामाय नमः त्वचे ओम लक्ष्मीपते नमः चर्मणे ओम मुराय नमः मांसे ओम शं शान्त समिते नमः हृदये ओम जर्गुणाय नमः मेरसे ओम तन्ताराय नमः मज्जाय नमः मौकाय नमः तदुजो ओम नालुकाय नमः प्राणे ओम शं लक्ष्मीमाय नमः जीवे मातृकां न्यासेन श्री वेदव्यासमूर्ति प्रियतां। ओम नमो नारायणाय ओम नमो नारायणाय ओम नमो नारायणाय इति मन्त्रेण प्राणायामः। ओम प्रजापत्यात्मन वासुदेवाय कौचाय ओम ओम प्राय शक्त्यात्म लक्ष्मी नारायणाभ्याम ओम प्राय कलात्मे लक्ष्मी नारायणाभ्याम लक्ष्मी नारायणाभ्याम मत्यात्मे लक्ष्मी नारायणाभ्याम ओम प्राय कालात्मे लक्ष्मी नारायण ओम प्राय पुरुषात्मे ब्रह्मवायुभ्याम ओम प्राय अव्यक्तात्मे ब्रह्माणि भारतीभ्याम दक्षिणबाहो ओम प्राय महदात्मे ब्रह्मवायुभ्याम वामबाहो ओम प्राय अहंकारात्मे गरुडाशेष रुद्रेभ्यो नमः दक्षिणोरौ ओम प्राय मनात्मने स्कंदेन्द्राभ्याम वामोरौ तथा दक्षिणास्तांगुलीशो ओम प्राय श्रोतात्मे दिग्देवताभ्यो नमः ओम प्राय त्वगात्मे प्राणाय नमः ओम प्राय चक्षुरात्मे सूर्याय नमः ओम प्राय जीवात्मे वरुणाय नमः ओम प्राय घ्राणात्मे अश्विभ्यां नमः तथा वामहस्तांगुष्ठादि पञ्चाङ्गुलीशो ओम प्राय वागात्मे वह्नये नमः ओम प्राय पाण्यात्मे दक्षाय नमः प्राय पादात्मे जयन्ताय नमः ओम प्राय वायुवात्मे मित्राय नमः ओम प्राय उपस्थात्मे मनवे नमः तथा दक्षिणपादांगुष्ठादि पञ्चाङ्गुलीशो ओम प्राय शब्दात्मे बृहस्पति प्राणाभ्याम ओम प्राय स्पर्शात्मे पानाय नमः ओम प्राय रूपात्मे व्यानाय नमः ओम प्राय रसात्मे उदानाय नमः ओम प्राय गन्धात्मे समानाय नमः तथा वामपादांगुष्ठादि पञ्चाङ्गुलीशो ओम प्राय आकाशात्मे महागणपते नमः ओम प्राय वायुवात्मे प्रभवायवे नमः ओम प्राय तेजात्मे वह्नये नमः ओम प्राय वाग्ने वरुणाय नमः ओम प्राय पृथिव्यात्मे शनैश्चराभ्यां नमः तत्त्वज्ञानेन भगवान् प्रियताम भवतु तत्सच्री कृष्णार्पणमस्तु। मूर्तेष्टापिध्येयाश्चक्रशृङ्गवराभये युक्ता प्रदीपौर्णा च सर्वाभरणपूजिता ओम विश्वाय नमः शिरसि ओम नम तेजाय नमः नेत्रयोः ओम प्राज्ञाय नमः नासायां नाम तुर्याय नमः वाचे रामात्मने नमः हृदये ओम यं मन्त्रात्मने नमः नाभो नाम परमात्मने नमः जान्वोः ओम ज्ञानात्मने नमः पादयोः चक्रशृङ्गवराभीति हस्तान्येतानि सर्वदा मूलरूपसवर्णानि कृष्णवर्णासि कोच्यते ओम गदोल्काय हृदयाय नमः महोल्काय चरते स्वाहा वीरोल्काय शिखाय कौलाय कौचाय ओम सहस्रोल्काय अस्त्राय फट अस्य श्री नारायणाष्टाक्षर मन्त्रस्य अन्तर्यामि निर्देशते देवी गायत्री मुखे नारायण देवता हृदये यद्धातुमाभासदानन्द्यकदेवां चक्रशृङ्गदा पद्मधरोध्येयोमीश्वरा लक्ष्मीधराभ्यामाश्रित सुमूर्तिगणमध्यगः ब्रह्मवायुशिवायुशैवचक्रादिकैरपि सेव्यमानदिकम्भक्त्या नित्यविशेषचक्रमामूर्तयोषाभिधेया चक्रशृङ्गवराभयैः सर्वाभरणभूषिताः मूलमन्त्रं जपं करिष्ये। ओम नमो नारायणाय ओम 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 ओम यां वेदव्यास इति मन्त्रेण प्राणायामः। अस्य श्री ओम व्याम हृदयाय नमः ओम वेदव्यास शिरसे स्वाहा ओम नमः शिखाय फट ओम व्याम कवचाय ओम वेदव्यासाय नेत्राभ्यां फट ओम नमः अस्त्राय फट। अस्य श्री वेदव्यासाष्टाक्षर मन्त्रस्य ब्रह्मर्षिः शिरसि गायत्री छन्दः मुखे श्री वेदव्यासो देवता हृदये विज्ञानरोचि परिपूरितान्तर्बाह्याण्डकोटं हरितोपलाभं तर्काभयेतं विधिचर्व पूर्वगीर्वाण विज्ञानदमानतोऽस्मि। ओम व्याम वेदव्यासाय नमः ओम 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 सानिध्यं गुरुदेवेश सर्वसम्पत्करो मम विभो सकललोकेश कृष्ण विष्णु हरे प्रभो त्वां भक्त्या पूजयाम्यद्य भोगैरर्घ्यादिविक्रमात् पूजावसानपर्यन्तम् अत्र स्थित्वा जनार्दन भक्तस्य मम पूजां त्वं गृहीत्वा पाहि मां प्रभो नारायण नमस्ते सुप्रणदारिनाशन प्रसन्नो भव मे नित्यं कृपया भक्तवत्सल। शङ्खचक्रदात्मादिभ्यो नमिते आयुधान्याभरणादीनि विसृज्य स्नानार्थं मज्जनदरसनमागच्छेति विज्ञाप्य ॐ इदं विष्णुर्विचक्रमे त्रेधानि दहते पदं नमुळमसमाश्रे पादुके विष्णविर्भयेत ॐ भद्रं कर्णे विष्णुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुषमांसस्तनोभिर्व्याशेम देवहि तं यदायुः ततः करचरणमुखप्रक्षालनार्थमुदकन्दन्तकाचं च निवेदयेत लक्ष्मीहस्तेन केशसंस्करणं मङ्गलवर्धनं तदङ्गतैलाभ्यङ्गं कस्तूर्यादिकल्केन सुवर्णपात्रे उष्णोदकेन स्नानं समर्पयामिति पात्रान्तरे जलं निक्षिप्य सकृच्छालग्रामे तुलसीदलं दत्त्वा अर्घ्यादीन् शङ्खेन मूलेन दद्यात्। ओम एतावान् महिमातो ज्ञायांशु पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। ओम नमो नारायणाय ओम समर्पयामि। Thank you. नमो नारायणाय ओम महाभिषेक स्नानं समर्पयामि। केशवाय नारायणाय मम आचमनं समर्पयामि। तदस्तु प्रतिष्ठिततमया वाचा शंस्तव्यं तस्मादिवेदूरैव पशो लभते ग्रहाणे वै नानाजिगमेति ग्रहाणि पशूनां प्रतिष्ठा प्रतिष्ठा सुप्रतिष्ठितमस्तु। ओम तय्यज्ञं वरेषे प्रौक्षं पुरुषं जातमकृतः तेन देव अयजन्तदाज्ञार्जयते। ओम योत्राणि पीवसावसाते उरक्षिद्रामन्तवो सर्गाः अवातिरतमन्द्रतान् विश्वरतेन मित्रावरुणा सुचेते। ओम नमो नारायणाय ओम वस्त्रमिदं समर्पयामि। आचमनार्थे जलं दत्त्वा ओम नमो नारायणाय ओम किरीटादिभूषणं समर्पयामि। इति तुलसीं दत्त्वा ओम तस्मात् जिज्ञासर्वोक्तं प्रजाज्ञं पशून्तांश्च वायव्यानारण्यान् ग्राम्याशये ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्निं प्रजमं जजुप्रं यज्ञोपवीतं बलमस्तु तेजः। ओम ओम नमो नारायणाय ओम यज्ञोपवीतयुग्मं समर्पयामि। आचमनार्थे जलं दत्त्वा तुलसी कुन्दमन्दार पारिजाताम्बुजे सुया पञ्चविरगतिता वैजयन्ती इति कथ्यते। ओम ओम नमो नारायणाय ओम वैजयन्ती मालार्थे तुलसी मालां समर्पयामि। भोगसिंहासनमागच्छेत्यासनं दत्त्वा ओम तस्मात् यज्ञात् सर्वोदरचस्सामानि यज्ञे चन्दां यज्ञे तस्मात् यजुस्तस्मात् जायत। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरम् विलेपनं श्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। ओम गन्धद्वारां नित्यपुष्टां क्रीणीम ईश्वरीं सर्वभूतानां दाम्योपवये श्रियम्। ओम ओम नमो नारायणाय ओम श्रीगन्धं समर्पयामि। ओम तस्मादश्वा जायन्त एकेचो भयातः गावो अजनिरे तस्मात् तस्मात् जाताः जावयाः। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया रतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ओम नमो नारायणाय ओम पुष्पं समर्पयामि। देवससन्ध्यां कारयित्वा विष्णुगायत्री शङ्खेन अर्घ्यत्रयं दत्त्वा ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। चक्राभिमानिन्यै ओम दुन्द्रगायै नमः। शङ्काभिमानिन्यै ओम श्रीं श्रियै नमः। गदाभिमानिने ओम मां वायवे नमः। पद्माभिमानिन्यै ओम भूं भूम्यै नमः। चर्माभिमानिन्यै ओम दुन्द्रगायै नमः। खड्गाभिमानिन्यै ओम विद्यायै नमः। शार्गाभिमानिन्यै ओम तं सरस्वत्यै नमः। बाणाभिमानिने ओम पंचात्मक मुख्य प्राणाय नमः। श्रीवत्साभिमानिने ओम लं लक्ष्म्यै नमः। वनमालात्मिकायै ओम श्रीं श्रियै नमः। मुसलाभिमानिने ओम श्रीं शेषाय नमः। इति सम्पूज्य देवत्यावरणपूजां करिष्ये। मध्ये ओम श्री नारायणाय नमः। वामे लं लक्ष्मी नमः। दक्षिणे चन्द्राय नमः। प्रथमावरणं समर्पयामि। पूर्वादिचतुर्दिक्षु ओम क्रंक्रदोल्गाय नमः। ओम ओल्गाय नमः। भीमवीरोल्गाय नमः। जिंजिल्गाय नमः। अग्न्यादिकोणेषु ओम तं सहस्रोल्गाय नमः। तं सहस्रोल्गाय नमः। तं सहस्रोल्गाय नमः। द्वितीयावरणं समर्पयामि। पूर्वादिचतुर्दिक्षु वाम वासुदेवाय नमः। तं संकर्षणाय नमः। परं प्रद्युम्नाय नमः। मनुष्याय नमः। अग्न्यादिकोणेषु मायाय नमः। जञ्जयाय नमः। कत्यय नमः। शां शान्त्यै नमः। तृतीयावरणं समर्पयामि। पूर्वादिचतुर्दिक्षु द्वौ द्वौ कोणेषु एकैकम् ओम केशवाय नमः। नाम नारायणाय नमः। मां माधवाय नमः। गं गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वाम वामनाय नमः। श्रीं श्रीधराय नमः। श्री केशाय नमः। पद्मनाभाय नमः। दाम दामोदराय नमः। समर्पयामि। पूर्वार्चितदेशो द्वौ द्वौ कोणिश्च एकैकम् ओम मत्स्याय नमः। ओम कुर्माय नमः। ओम वराहाय नमः। नाम नरसिंहाय नमः। वाम वामनाय नमः। वाम भार्गवाय नमः। राम राघवाय नमः। कृष्ण कृष्णाय नमः। बुद्धाय नमः। कंकल्किने नमः। अनन्ताय नमः। विश्वरूपाय नमः। पंचमावरणं समर्पयामि। पूर्वादिचतुर्दिक्षु ओम अनन्ताय नमः। ब्रह्मणे नमः। वायवे नमः। ईशानाय नमः। ओम आत्मकोणेषु मां अरुणे नमः। गां गायत्रे नमः। भां भारते नमः। किं गिरिजाय नमः। देवताय किरणाय नमः। तद्वां मरुतो परिणेमं शं चष्टावरणं समर्पयामि। तथा व्यासशिष्यान् आवाहयेत। ओम बादरये नमः। बादरिम् आवाहयामि। ओम जैमिनये नमः। जैमिनीम् आवाहयामि। ओम सुमन्तवे नमः। सुमन्तुम् आवाहयामि। ओम वैशम्पायनाय नमः। वैशम्पायनम् आवाहयामि। ओम पैलाय नमः। पैलम् आवाहयामि। ओम अश्मरथ्याय नमः। अश्मरथ्यम् आवाहयामि। ओम काशकृत्स्नाय नमः। काशकृत्स्नम् आवाहयामि। ओम लोमशाय नमः। लोमशम् आवाहयामि। ओम इम इंद्राय सुराधिपते शचीसहिताय वज्रस्ताय ऐरावतवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुवार्षदाय नमः। ओम अग्नये तेजोधिपतये स्वाहा सहिताय शक्तितोमरसाय मेघवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ओम यज्ञमाय धर्माधिपतये श्यामला सहिताय दण्डहस्ताय महिषवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ओम निनर्तये रक्षोधिपतये तामसी सहिताय हसिहस्ताय पुष्पकवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ओम वरुणाय जलाधिपतये भागीरथी सहिताय वाचस्ताय मकरवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ओम वाम वायवे ज्ञानाधिपतये भारती सहिताय वदास्ताय मेघवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ओम सोम सोमाय नक्षत्रमण्डलाधिपतये रोहिणी सहिताय कुमुदस्ताय तुरगवाहनाय सपुत्राय सपरिवाराय परिग्रहाय श्री विष्णुपार्षदाय नमः। ओम ईशानाय विद्याधिपतये पार्वती सहिताय त्रिशूलहस्ताय वृषभवानाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। वर्णयोर्मध्ये ओम श्रीं शेषाय नागाधिपतये वारुणी सहिताय मुसलायुधाय कूर्मवाहनाय सपुत्राय सपरिवाराय सपरिग्रहाय श्री विष्णुपार्षदाय नमः। ईशेन्द्रियोर्मध्ये ओम ब्रह्म ब्रह्मणे सत्यलोकाधिपतये सरस्वती सहिताय अक्षमालहस्ताय हंसवाहनाय सपुत्राय परिवाराय परिग्रहाय श्री विष्णुपार्षदाय नमः। इति सप्तमावरण पूजां समर्पयामि। आवरण देवताभ्यो नमः। अर्घ्यं राज्यं चाचमनं साचा मम मधुपर्ककं तपनमनमन्त्रैव समर्पयामि। भद्रद्वारपाल पूजादिक्षु द्वौ द्वौ कोणेषु एकैकम्। ओम मम चरणाभाय नमः। ओम हरीश्वराय नमः। ओम गंगाधराय नमः। जय नमः। ओम विजयाय नमः। विजयाय नमः। भद्राय नमः। सुभद्राय नमः। धाम धात्रे नमः। विधात्रे नमः। ममतेश्वराय नमः। निरूपाक्षाय नमः। अस्य श्री वेदव्यास अष्टोत्तरनामस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्री वेदव्यासो देवता श्री वेदव्यास प्रीत्यर्थे समर्पणं करिष्ये। तद्ध्यानं ज्ञानरोचि परिपूरितान्तर्बाह्याण्डकोशं हरितोपलाभं तर्काभयेदं विधि सर्वपूर्वगीर्वाण विज्ञानसमानतोऽस्मि। ओम वेदव्यासाय नमः। ओम ओम जगन्नाथाय नमः। ओम ओम पाराशर्याय नमः। ओम ओम तपोधनाय नमः। ओम ओम वेदवेदार्थ तत्त्वज्ञाय नमः। ओम ओम पुराणपुरुषोत्तमाय नमः। ओम ओम वेदोद्धाराय नमः। ओम ओम वेदगम्याय नमः। ओम ओम मूलवेदविभाजकाय नमः। ओम ओम दिव्ययोगासनारूढाय नमः। ओम ओम योगपटलसत्कटाय नमः। ओम ओम ज्ञानानन्दाय नमः। ओम ओम ज्ञानसूर्याय नमः। ओम ओम कोटिमन्मथ सुन्दराय नमः। ओम ओम पुण्यराशये नमः। ओम ओम परर्षये नमः। ओम ओम प्रद्युम्नाय नमः। ओम ओम परदेवतायै नमः। ओम ओम अनन्तवीर्याय नमः। ओम ओम अनन्तश्रियै नमः। ओम ओम अनन्तशयनाय नमः। ओम ओम विभवे नमः। ओम ओम अनन्तादित्य सङ्काशाय नमः। ओम ओम अनन्तशीर्षाय नमः। ओम ओम स्वयंभवाय नमः। ओम ओम अनिरुद्धाय नमः। ओम ओम लोकभर्त्रे नमः। ओम ओम लोकातीताय नमः। ओम ओम गुरवे नमः। ओम ओम विश्वयोनये नमः ओम ओम विश्वरूपाय नमः ओम ओम विश्वचेष्टाय नमः ओम ओम प्रभवे नमः ओम ओम संकर्षणाय नमः ओम ओम सुरानंदाय नमः ओम ओम कमलापतये नमः ओम ओम अच्युताय नमः ओम ओम नारायणाय नमः ओम ओम हरये नमः ओम ओम कृष्णाय नमः ओम ओम केशवाय नमः ओम ओम केशिसूदनाय नमः ओम ओम महाधनाय नमः ओम ओम परानंदाय नमः ओम ओम गोविंदाय नमः ओम ओम भक्तवत्सलाय नमः ओम ओम धर्मदीप्तांगाय नमः ओम ओम इंद्रनीलसमुद्युतये नमः ओम ओम श्रीकेशाय नमः ओम ओम महाबाहवे नमः ओम ओम प्राग्वंशाय नमः ओम ओम अमितविक्रमाय नमः ओम ओम पद्मनाभाय नमः ओम ओम पद्मगर्भाय नमः ओम ओम सर्वसिद्धिप्रदायकाय नमः ओम ओम वामनाय नमः ओम ओम भामनाय नमः ओम ओम कृष्णाय नमः ओम ओम दर्गाभीतिवरद्वन्द्वाय नमः ओम ओम महावराहाय नमः ओम ओम देवेशाय नमः ओम ओम राजिष्णवे नमः ओम ओम अनघाय नमः ओम ओम अक्षयाय नमः ओम ओम स्वयंभू सर्वपूर्वेभ्याय नमः ओम ओम दिव्ययज्ञोपवीतधृते नमः ओम ओम उपेन्द्राय नमः ओम ओम परमात्मने नमः ओम ओम जटाजूटविभूषिताय नमः ओम ओम वनमालिने नमः ओम ओम मेखलांगाय नमः ओम ओम अनादिज्ञानभञ्जकाय नमः ओम ओम तम्बुग्रीवाय नमः ओम ओम रक्तवाहवे नमः ओम ओम पद्मपत्राय तीक्ष्णाय नमः ओम ओम नारसिंहवपुषे नमः ओम ओम श्रीमते नमः ओम ओम अजाय नमः ओम ओम अनन्ताधिकाय नमः ओम ओम प्रभवे नमः ओम ओम महोदधिशयाय नमः ओम ओम विष्णवे नमः ओम ओम विश्वव्यापिने नमः ओम ओम जनार्दनाय नमः ओम ओम परार्धये नमः ओम ओम प्राणदाय नमः ओम ओम सौम्याय नमः ओम ओम वासिष्ठान्वय संभवाय नमः ओम ओम जगत्स्रष्ट्रे नमः ओम ओम जगत्पात्रे नमः ओम ओम विश्वसंहारकारणाय नमः ओम ओम अधोक्षजाय नमः ओम ओम अव्ययाय नमः ओम ओम साक्षिणे नमः ओम ओम योगीश्वराय नमः ओम ओम रुक्रमाय नमः ओम ओम वासुदेवाय नमः ओम ओम महाबोधाय नमः ओम ओम मायातीताय नमः ओम ओम जगन्मयाय नमः ओम ओम मुदानंदाय नमः ओम ओम भर्त्रे नमः ओम ओम मुकुंदाय नमः ओम ओम मुनिसेविताय नमः ओम ओम द्वैपायनाय नमः ओम ओम देवगुरवे नमः ओम ओम भगवते नमः ओम ओम बादराय नमः ओम ओम केशवाय नमः ओम ओम नारायणाय नमः ओम ओम माधवाय नमः ओम ओम गोविंदाय नमः ओम ओम विष्णवे नमः ओम ओम मधुसूदनाय नमः ओम ओम त्रिविक्रमाय नमः ओम ओम वामनाय नमः ओम ओम श्रीधराय नमः ओम ओम ऋषिकेशाय नमः ओम ओम पद्मनाभाय नमः ओम ओम दामोदराय नमः ओम ओम संकर्षणाय नमः ओम ओम वासुदेवाय नमः ओम ओम प्रद्युम्नाय नमः ओम ओम अनिरुद्धाय नमः ओम ओम पुरुषोत्तमाय नमः ओम ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम ओम अच्युताय नमः ओम ओम जनार्दनाय नमः ओम ओम उपेन्द्राय नमः ओम ओम हराय नमः ओम ओम कृष्णाय नमः ओम ओम मत्स्याय नमः ओम ओम कूर्माय नमः ओम ओम वराहाय नमः ओम ओम नारसिंहाय नमः ओम ओम वामनाय नमः ओम ओम भार्गवाय नमः ओम ओम राघवाय नमः ओम ओम कृष्णाय नमः ओम ओम बुद्धाय नमः ओम ओम कल्किने नमः ओम ओम वृद्धोल्काय नमः ओम ओम महोल्काय नमः ओम ओम वीरोल्काय नमः ओम ओम जुल्काय नमः ओम ओम सहस्रोल्काय नमः ओम अनेन वेदव्यासष्टोत्तरशतनामभिः केशवादिचतुर्विंशतिनामभिः मत्स्यादिदशनामभिः वृद्धोल्कादि पञ्चनामभिः च तुलसीदास श्री वेदव्यासमूर्ति प्रियतां प्रीतो भवतो तत् श्री कृष्णार्पणमस्तु। वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिमाद्यादि वरदे वरप्रदम् नमामि निखिलाधीश कृष्णपीठवत नत्कमशमनेर्काभं श्रीपते पादपङ्कजम्। हरे। नीलवृत्ता जगद्रक्षा केवलोद्योगिनो निशम्म सततं चिन्तये कण्ठम् मासकौस्तुभभासकम् वैकुण्ठस्याखिला वेदा उद्गीर्यन्ते जय्यथा हरे रामनाथ सहस्रामितकान्तिमत् श्रीमते मन्दस्मितमदीशितो रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। सीताय पतये नमः। सीताय पतये नमः। रत्न जडित सिंहासन, रत्न जडित सिंहासन, वरिशोभे रघुनंदन, वरिशोभे रघुनंदन, रत्न जडित सिंहासन, रत्न जडित सिंहासन, वरिशोभे रघुनंदन, परिशोभे रघुनंदन, वरिशोभे रघुनंदन, परिशोभे। व्यासाय भवनाशाय श्रीशाय गुणराशये हृदयाय शुद्धविद्या स्वागत करता मी वेदघोषाना योरे योरे बादरायणा। वामांकिते सीताबाई वामांकिते सीताबाई जगजननी माझी आई जगजननी माझी आई वामांकिते सीताबाई वामांकिते सीताबाई जगजननी माझी आई जगजननी माझी आई पश्चात भागी लक्ष्मण पश्चात भागी लक्ष्मण पुढे अंजनी नंदन पुढे अंजनी नंदन वरी शोभे रघुनंदन वरी शोभे रघुनंदन रत्न सिंहासन रत्न खचित सिंहासन वरी शोभे रघुनंदन वरी शोभे रघुनंदन वरी शोभे रघुनंदन वरी शोभे। भरत शत्रुघ्न भाई भरत शत्रुघ्न भाई चामर डुलती दोन्ही बाई चामर डुलती दोन्ही बाई चामर डुलती दोन्ही बाई नळ नीळ जांबवंत नळ नीळ जांबवंत सुग्रीव विभीषण भक्त सुग्रीव विभीषण भक्त वरी शोभे रघुनंदन वरी शोभे रघुनंदन।